श्रीगणेशाय नमः। अथ श्री शिवाष्टोत्तरशतनामस्तोत्रम्। अथ ध्यानम्। शान्ताकारं शिखिरशयनं नीलकण्ठं सुरेशं विश्वधारं स्फटिकसदृशं शुभ्रवर्णं शुभाङ्गं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथम्। अथ विनियोगः। ॐ अस्य श्री शिवाष्टोत्तरशतदिव्यनामस्तोत्रमालामन्त्रस्य नारायण ऋषिः अनुष्टुप् छन्दः। श्री सदाशिवः परमात्मा देवता गौरी उमाशक्तिः। श्री शाम्ब सदाशिव प्रीत्यर्थे पाठे विनियोगः। पार्वत्युवाच शरीरार्धमहं शम्भोर्येन प्राप्स्यामि केशव तदिदानी समाचक्ष्व स्तोत्रं शीघ्रफलप्रदम्। नारायण उवाच अस्ति गुह्यतमं गौरी नाम्नामष्टोत्तरं शतं शम्भोरहं प्रवक्ष्यामि पठतां शीघ्रकामदम्। श्रीविष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गे विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपाले कामारे रन्दकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवचे कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिर्नीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारात्रिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणो रहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशो रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः विष्णुना कथितं पूर्वं पार्वत्या इष्टसिद्धये शङ्करस्य प्रिया गौरी जप्त्वा शम्भुप्रसादतम् त्रैलोक्यमनवहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाच्छूलपाणिनः यस्त्रिसन्ध्यं पठेन्नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रतिरावृत्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्या न संशयः सकृद्वा नामभिपूज्य कुलकोटिं समुद्धरेत् बिल्वपत्रः प्रशस्तैश्च पुष्पैश्च तुलसीदलः तिलाक्षतेर्यजेध्यस्तु
जीवन्मुक्तो न संशयः। नाम्नामेषां पशुपते रेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते। पार्वत्युवाच शरीरार्धमहं शम्भोर्येन प्राप्स्यामि केशव तदिदानीं समाचक्ष्व स्तोत्रं शीघ्रफलप्रदम्। नारायण उवाच अस्ति गुह्यतमं गौरी नाम्नामष्टोत्तरं शतं शम्भोरहं प्रवक्ष्यामि पठतां शीघ्रकामदम्। श्रीविष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गे विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपाले कामारे रन्दकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवचे कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिर्नीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारात्रिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणो रहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः विष्णुना कथितं पूर्वं पार्वत्या इष्टसिद्धये शङ्करस्य प्रिया गौरी जप्त्वा शम्भुप्रसादम् त्रैलोक्यमनवहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाच्छूलपाणिनः यस्त्रिसन्ध्यं पठेन्नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रतिरावृत्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्या न संशयः सकृद्वानामभिपूज्य कुलकोटिं समुद्धरेत् बिल्वपत्रः प्रशस्तैश्च पुष्पैश्च तुलसीदलः तिलाक्षतैर्यजेध्यस्तु जीवन्मुक्तो न संशयः नाम्नामेषां पशुपते रेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते। पार्वत्युवाच शरीरार्धमहं शम्भोर्येन प्राप्स्यामि केशव तदिदानीं समाचक्ष्व स्तोत्रं शीघ्रफलप्रदम्। नारायण उवाच अस्ति गुह्यतमं गौरी नाम्नामष्टोत्तरं शतं शम्भोरहं प्रवक्ष्यामि पठतां शीघ्रकामदम्। श्रीविष्णुरुवाच ॐ शिवो महेश्वरः
शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खटवाङ्गे विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपाले कामारे रन्दकासुरशोदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधे भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवचे कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयी मूर्तिर्नीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारात्रिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणु रहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः विष्णुना कथितं पूर्वं पार्वत्या इष्टसिद्धये शङ्करस्य प्रिया गौरी जप्त्वा शम्भुप्रसादतम् त्रैलोक्यमनवहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाच्छूलपाणिनः यस्त्रिसन्ध्यं पठेन्नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रतिरावृत्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्त्या न संशयः सकृद्वा नामभिपूज्य कुलकोटिं समुद्धरेत् बिल्वपत्रः प्रशस्तैश्च पुष्पैश्च तुलसीदलः तिलाक्षतैर्यजेध्यस्तु जीवन्मुक्तो न संशयः नाम्नामेषां पशुपते रेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते पार्वत्युवाच शरीरार्धमहं शम्भोर्येन प्राप्स्यामि केशव तदिदानीं समाचक्ष्व स्तोत्रं शीघ्रफलप्रदम् नारायण उवाच अस्ति गुह्यतमं गौरी नाम्नामष्टोत्तरं शतं शम्भोरहं प्रवक्ष्यामि पठतां शीघ्रकामदम् श्रीविष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खटवाङ्गे विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपाले कामारे रन्दकासुरशोदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधे भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवचे
कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिर्नीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः इत्तिवासा पुरारात्रिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणो रहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशो रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः विष्णुना कथितं पूर्वं पार्वत्या इष्टसिद्धये शङ्करस्य प्रिया गौरी जप्त्वा शम्भुप्रसादतम् त्रैलोक्यमनवहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाच्छूलपाणिनः यस्त्रिसन्ध्यं पठेन्नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रतिरावृत्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्त्या न संशयः सकृद्वा नामभिपूज्य कुलकोटिं समुद्धरेत् बिल्वपत्रः प्रशस्तैश्च पुष्पैश्च तुलसीदलः तिलाक्षतैर्यजेध्यस्तु जीवन्मुक्तो न संशयः नाम्नामेषां पशुपते रेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते पार्वत्युवाच शरीरार्धमहं शम्भोर्येन प्राप्स्यामि केशव तदिदानीं समाचक्ष्व स्तोत्रं शीघ्रफलप्रदम् नारायण उवाच अस्ति गुह्यतमं गौरी नाम्नामष्टोत्तरं शतं शम्भोरहं प्रवक्ष्यामि पठतां शीघ्रकामदम् श्रीविष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गे विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपाले कामारे रन्दकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवचे कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिर्नीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः इत्तिवासा पुरारात्रिर्भगवान्
भगवान् प्रमथाधिपः मृत्युञ्जयसूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणु रहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः विष्णुना कथितं पूर्वं पार्वत्या इष्टसिद्धये शङ्करस्य प्रिया गौरी जप्त्वा शम्भुप्रसादम् त्रैलोक्यमनवहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाच्छूलपाणिनः यस्त्रिसन्ध्यं पठेन्नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रतिरावृत्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्त्या न संशयः सकृद्वा नामभिपूज्य कुलकोटिं समुद्धरेत् बिल्वपत्रः प्रशस्तैश्च पुष्पैश्च तुलसीदलः तिलाक्षतैर्यजेध्यस्तु जीवन्मुक्तो न संशयः नाम्नामेषां पशुपते रेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते पार्वत्युवाच शरीरार्धमहं शम्भोर्येन प्राप्स्यामि केशव तदिदानीं समाचक्ष्व स्तोत्रं शीघ्रफलप्रदम् नारायण उवाच अस्ति गुह्यतमं गौरी नाम्नामष्टोत्तरं शतं शम्भोरहं प्रवक्ष्यामि पठतां शीघ्रकामदम् श्रीविष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खटवाङ्गे विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपाले कामारे रन्दकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवचे कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिर्नीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयसूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणु रहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्ष सहस्रपात्
अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः। विष्णुना कथितं पूर्वं पार्वत्या इष्टसिद्धये शङ्करस्य प्रिया गौरी जप्त्वा शम्भुप्रसादतम्। त्रैलोक्यमनवहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाच्छूलपाणिनः। यस्त्रिसन्ध्यं पठेन्नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रतिरावृत्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्त्या न संशयः। सकृद्वानामभिपूज्य कुलकोटिं समुद्धरेत्। बिल्वपत्रः प्रशस्तैश्च पुष्पैश्च तुलसीदलः तिलाक्षतैर्यजेध्यस्तु जीवन्मुक्तो न संशयः। नाम्नामेषां पशुपते रेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते। पार्वत्युवाच शरीरार्धमहं शम्भोर्येन प्राप्स्यामि केशव तदिदानीं समाचक्ष्व स्तोत्रं शीघ्रफलप्रदम्। नारायण उवाच अस्ति गुह्यतमं गौरी नाम्नामष्टोत्तरं शतं शम्भोरहं प्रवक्ष्यामि पठतां शीघ्रकामदम्। श्रीविष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपाले कामारे रन्दकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवचे कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिर्नीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारात्रिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणो रहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशो रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः विष्णुना कथितं पूर्वं पार्वत्या इष्टसिद्धये शङ्करस्य प्रिया गौरी जप्त्वा शम्भुप्रसादतम्। त्रैलोक्यमनवहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाच्छूलपाणिनः यस्त्रिसन्ध्यं पठेन्नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रतिरावृत्त्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्त्या न संशयः। सकृद्वानामभिपूज्य
कुलकोटिं समुद्धरेत्। बिल्वपत्रः प्रशस्तैश्च पुष्पैश्च तुलसीदलः तिलाक्षतैर्यजेध्यस्तु जीवन्मुक्तो न संशयः। नाम्नामेषां पशुपते रेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते।